श्रीवाराहि द्वादशनामस्तोत्रम् अस्य श्रीवाराहि द्वादशनामस्तोत्रस्य अश्वाननऋषिः अनुष्टुप्छन्दः श्रीवाराहि देवता श्रीवाराहि प्रसादसिद्ध्यर्थम् सर्वसङ्कटहरणजपे विनियोगः हयग्रीव उवाच शृणुद्वादशनामानि तस्या देव्याः यथा कर्णनमात्रेण प्रसन्ना सा भविष्यति च सङ्केता समयेश्वरी तथा समयसङ्केता वाराही पौत्रिणी शिवा वार्ताली च महासेना आज्ञा चक्रेश्वरी तथा अरिग्नी चेति सम्प्रोक्तम् नाम द्वादशकं मुने नाम द्वादशकाभिख्य वज्रपञ्जरमध्यगः सङ्कटे दुःखमाप्नोति न कदाचन मानवः ये तैर्नामभिरभ्रस्थाः सङ्केतां बहुतुष्टुः तेषामनुग्रहार्थाय प्रचचाल च सा पुनः ओम्